अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। इदानीं विषयः चलति। शततमा कारिका अस्ति, तावत्पर्यन्तं 99 पर्यन्तं जातम्। इदानीं कारिका 100। तत्र विषयः एवमस्ति, किञ्चित् पुनः स्मारयामि। विषयः भवन्तः जानन्ति, तदा प्रथम 100-1 कश्चन विषयः चलति। तस्य विषये एकवारं पुनः स्मारयामि। 95 तः 101 पर्यन्तं ध्वनिकालः स्फोटे इति विषयः चलति। तत्र स्फोटस्य ध्वनेः व्यङ्ग्यव्यञ्जकभावः, ध्वनिस्फोटयोः समानदेशत्वं, व्यञ्जकगतम् अनित्यत्वं व्यङ्ग्ये नास्ति इति विषयत्रयं तत्र चर्च्यते। तत्र प्रथमविषयद्वयं चर्चितमस्ति, इदानीं तस्य अग्रे अनुवर्तते। तत्र वयम् अन्तिमकारिकायां प्रकाशकानां भेदांश्च प्रकाशो अर्थो अनुवर्तते तैलोदकादिभेदे तत् प्रत्यक्षं प्रतिबिम्बके इति उक्तम्। तावद्यन्तं तत्र उक्तम्, अर्थात् प्रकाशकानां भेदान् प्रकाशः अर्थः अनुवर्तते तत् तैलोदकादिभेदे प्रतिबिम्बके प्रत्यक्षं भासते इति। कारणं तत्र अस्माभिः उक्तं, यदा प्रकाशस्य विषयः भवति पदार्थः, तत् प्रकाशकानां भेदानुसारं तत्रापि भेदः दृश्यते इति उक्तं। तदनुसारं सूर्यस्य प्रतिबिम्बं तैले, उदके, जले, दर्पणे च भिन्नभिन्नप्रकारेण दृश्यते इति अपि उक्तं। तावदुक्त्वा इदानीं तत्र जन्यजनकभाव उत्पन्नभावः, तद् ध्वनिना शब्दस्य उत्पत्तिः न भवति। ध्वनिना शब्दस्य उत्पत्तिः नास्ति। अर्थात् ध्वनिद्वारा शब्दः उत्पन्नः अभवत् इति वक्तुं न शक्यते। तस्मिन् विषये इदानीम् अग्रिमा कारिका एवं व्यङ्ग्यव्यञ्जक तत्र विषयः एवमस्ति, यदा चन्द्रादिभ्यः अन्यत् प्रतिबिम्बं दर्पणादिषु उत्पद्यते तच्च न इति न अभिव्यञ्जकभेदेन अभिव्यङ्ग्यभेदः प्रतिबिम्बस्थले इति दृष्टत् तत्र एकनिमिषम्। यदा चन्द्रः चन्द्रस्य प्रतिबिम्बं च भवति, तर्हि चन्द्रस्य प्रतिबिम्बे चन्द्रे च भेदः अस्ति। तस्य कारणं किमस्ति? चन्द्रस्य तथा चन्द्रस्य प्रतिबिम्बस्य भेदः कथं भवति इति अस्ति। एकनिमिषं मम पुस्तकं निष्कासयामि। तत्र PDF मध्ये मम पठितुं कष्टम् अनुभवामि। चन्द्रादिभ्यो तत्र लिखितमस्ति, पठामः एकवारं। चन्द्रादिभ्यः
प्रकाश चंद्रादिभ्यः अन्यत् प्रतिबिंबं दर्पणादिषु उत्पद्यते तच्च नानैव इति न अभिव्यंजक भेदेन अभिव्यंग्य भेदः प्रतिबिंबस्थले इति दृष्टा सा असंगतिरिति आह। तत्र एवमस्ति, एतस्य आशयः एवमस्ति, यदा पर्वतः वा भवतु, सूर्यः वा भवतु, चन्द्रः वा भवतु, तत् कुत्रचित् पात्रे जले यदि तस्य प्रतिबिम्बः भवति चेत् तस्य प्रतिबिम्बः तत्र प्रतिबिम्बं तत्र उत्पन्नम् अभवत्, तत्र जले उत्पन्नम् अभवत्, अर्थात् चन्द्रः उत्पन्नः जले, सूर्यः उत्पन्नः जले, पर्वतम् उत्पन्नं जले इति व्यवहारः न योग्यः, तर्हि तत्र वस्तुतः एतद् कारणं तत्र यदा एवं किं भवति, एवं ध्वनिना कथं पुनः भवन्तः शब्दः ज्ञातः इति कथं वक्तुं शक्यते इति एकः प्रश्नः। अर्थात् चन्द्रः, चन्द्रस्य प्रतिबिम्बः, एतयोः द्वयोः मध्ये भेदः अस्ति। चन्द्रः भिन्नः, प्रतिबिम्बं भिन्नम्। तर्हि प्रतिबिम्बम् अनेकमस्ति, नाना अस्ति, तच्च नाना एव। प्रतिबिम्बं बहु अस्ति, दर्पणादि भिन्न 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 प्रतिबिम्बेषु तद्दृश्यते। तर्हि प्रतिबिम्बस्य दृष्टान्तम् अत्र योग्यं नास्ति, अर्थात् शब्दं ध्वनिना प्रतिबिम्बते इति वक्तुं न शक्यते। तद् वस्तुतः तत्र अभिव्यञ्जकयोः तत्र दृष्टान्तं तु योग्यं न भवति। प्रतिबिम्बं दृष्टान्तं कर्तुं न शक्नोति, कारणं पूर्वं प्रतिबिम्बस्य दृष्टान्तं वयं स्वीकृतवन्तः। तैल उदक जलेषु सूर्यस्य प्रतिबिम्बम् इति विषयं वयं स्वीकृतवन्तः। तर्हि अस्यां कारिकायां यदा प्रतिबिम्बं दृष्टान्तरूपेण स्वीकर्तुं न शक्यते इत्यस्य खण्डनं करोति आचार्यः। तर्हि दृष्टान्त असङ्गति अस्ति इति पूर्वपक्षः। तस्मिन् विषये दृष्टान्तं तु दृष्टान्तस्य असङ्गतिरस्ति, दृष्टान्तः योग्यः नास्ति। तस्मात् तस्मिन् विषये तद् दृष्टान्त असङ्गतिम् आशङ्कते पूर्वपक्षेण। मम मनसि आचार्यः तद् मनसि निधाय तस्मिन् विषये अग्रे प्रतिपादयति। कारिकां पठित्वा कारिकायाः अर्थं वयं पश्यामः। तत्र एवमस्ति, पठामः। विरुद्धपरिमाणेषु वज्रादर्शजलादिषु पर्वतादिसरूपाणां भावानां नास्ति संभवः। विरुद्धपरिमाणेषु वज्रादर्शजलादिषु पर्वतादिसरूपाणां भावानां नास्ति संभवः। अत्र पदच्छेदः एवमस्ति, विरुद्धपरिमाणेषु वज्रादर्शजलादिषु पर्वतादिसरूपाणां भावानां नास्ति संभवः इति अस्ति। विरुद्धपरिमाणेषु इति द्वयोः परिमाणः भिन्नः भवति तादृशवस्तुषु। तत्र एवमस्ति, यदा वज्रं वा भवतु, वज्रं नाम मणि, यत्किमपि तत्र यत्र प्रतिबिम्बः भवति तादृश आदर्शः, आदर्शो नाम दर्पणं,
जलं कस्मिंश्चित् पात्रे स्थापितं जलं एतस्य परिमाणं भिन्नमस्ति, पर्वतादीनां परिमाणं भिन्नमस्ति। पर्वतः वा भवतु, सूर्यः वा भवतु, चन्द्रः वा भवतु, एतेषां परिमाणं भिन्नम्। तर्हि एतयोः द्वयोः विरुद्धता अस्ति परिमाणे। तदेव विरुद्धपरिमाणेषु इति। विरुद्धपरिमाणेषु इत्युक्ते पर्वतपरिमाणापेक्षया विरुद्धं भिन्नम् अल्पं परिमाणं येषां तेषु इत्यर्थः। अर्थात् पर्वतपरिमाणापेक्षया विरुद्धं भिन्नम् अल्पं। यदा पर्वतस्य आकारः कियत् महान् भवति, जले पात्रे यत् जलं भवति तस्य परिमाणः तु अल्पः भवति। यदा दर्पणे पर्वतः दृश्यते, यदा एकं दर्पणं पर्वतस्य दूरे वयं पश्यामः, पर्वतः दर्पणे दृश्यते, परन्तु पर्वतदर्पणयोः परिमाणः तु समानः नास्ति। पर्वतापेक्षया दर्पणः तु अत्यन्तं लघुः अस्ति, अल्पः अस्ति। तर्हि एतेषां वस्तूनां किमस्ति, विरुद्धपरिमाणः अस्ति। तर्हि विरुद्धपरिमाणेषु वज्र आदर्श जलादिषु पर्वतादिस्वरूपाणां भावानां संभवः तु नास्ति इति आचार्यः एकं दृष्टान्तं प्रतिपादयति। अर्थात् एकस्मिन् रत्ने वा, एकस्मिन् दर्पणे वा, एकस्मिन् पात्रे वा पर्वतः वा नान्तर्भवति, चन्द्रो वा नान्तर्भवति। तेन कारणेन दर्पणादिषु पर्वतः अभिव्यक्तः भवति इति प्रयोगः भवति। उत्पन्नः भवति इति प्रयोगः न भवति। उत्पत्तिः तु न भवति। उत्पत्तिः कथं भवति? कारणं तद् विरुद्धपरिमाणमस्ति। पर्वतस्य आकारः कीदृशः, पात्रस्य आकारः कीदृशः। तर्हि तादृशमहान् पर्वतः अल्पे जले कथम् उत्पन्नः भवति? तत्तु सम्भवः एव नास्ति। तेन कारणेन वयं कस्य शब्दस्य प्रयोगं कुर्मः तत्र? पर्वतः दर्पणे वा, जले वा, रत्ने वा अभिव्यक्तः भवति इति वयं प्रयोगं कुर्मः। तस्य प्रयोगस्य आशयः सः अस्ति। व्यञ्जकाः एते सर्वे व्यञ्जकाः। के? रत्नदर्पणादयः व्यञ्जकाः। तत्र व्यञ्जकाः रत्नदर्पणादयः, तस्य भेदः व्यङ्ग्ये प्रतिबिम्बे दृश्यते। व्यङ्ग्यं किमस्ति? प्रतिबिम्बम् अस्ति। व्यञ्जकं किमस्ति? व्यञ्जकं नाम मणि, दर्पण, जलम् इत्यादिकं सर्वं व्यञ्जकमस्ति। अत्र व्यङ्ग्यं नाम किमस्ति? प्रतिबिम्बः भवति। तर्हि व्यञ्जकवस्तूनां रत्नदर्पणादीनां भेदः व्यङ्ग्ये प्रतिबिम्बेऽपि दृश्यते। अत्र कुत्रापि जन्यजनकभावः तु नास्ति एव। किं? यदा पात्रे जलमस्ति तत् पर्वतस्य जनकः वा? पर्वतात् जन्यम् अस्ति वा? जलात् जन्यम् अस्ति वा पर्वतः? तथा तु न भवति। जन्यजनकभावः तु न भवितुमर्हति। सूर्यः पात्रस्य जले उत्पन्नः भवति, उत्पन्नः अभवत् इति कोऽपि वदति वा? सूर्यः पात्रस्य जले दृश्यते इति वदति। पात्रस्य जले सूर्यस्य प्रतिबिम्बं दृश्यते इति दृष्ट्वा सूर्यः पात्रस्य जले दृश्यते इति प्रयोगः भवति। न तु सूर्यः पात्रे उत्पन्नः इति न वदति, सूर्यः दर्पणे उत्पन्नः इति न वदति। तेन किमस्ति? एवं स्फोटः अपि व्यञ्जकभेदं स्वीकरोति। व्यञ्जकस्य भेदः स्फोटे भवति। यदा अत्रापि एवम् अस्ति खलु, यदा जले दृश्यते चेत् किञ्चित् भिन्न आकारः भवति, रत्ने दृश्यते चेत् किञ्चित् भिन्न आकारः भवति प्रतिबिम्बस्य, तैले दृश्यते चेत् किञ्चित् भिन्नः आकारः भवति, वर्णभेदः भवति। एतत् सर्वं व्यङ्ग्यव्यञ्जकभेदः एतदस्ति एव। तद्वत् स्फोटः अपि व्यञ्जकस्य भेदं स्वीकरोति। व्यञ्जकस्य भेदं स्फोटं नाम ध्वनेः।
तर्हि तेन कारणेन व्यङ्ग्यव्यञ्जकयोः मध्ये ध्वनिस्फोटयोः मध्ये न तु जन्यजनकभावः, तत्र व्यङ्ग्यव्यञ्जकभावः एव भवति इति आचार्यः अत्र कथयितुम् इच्छति। अर्थात् तस्य कथम् उदाहरणं दत्त्वा यथा यथा वयम् एतद् वक्तुं न शक्नुमः ध्वनिना स्फोटः ध्वनयोः व्यङ्ग्यव्यञ्जकभावः अस्ति न तु जन्यजनकभावः। ध्वनिना स्फोटः उत्पन्नः इति न शक्यते वक्तुम् इति कथनस्य आशयः। ध्वनिना स्फोटः अभिव्यक्तः इत्येव वक्तुं शक्यते, कारणं ध्वनौ स्फोटः प्रतिबिम्बते। ध्वनिः व्यञ्जकः, स्फोटः व्यङ्ग्यम्। यथा प्रतिबिम्बः व्यञ्जके, जले, दर्पणे, तैले, वज्रे कुत्रापि वा भवतु प्रतिबिम्बो नाम व्यङ्ग्यः व्यञ्जके यदा प्रतिबिम्बते, यदा दृश्यते अभिव्यक्तः भवति, तद्वत् ध्वनिना किं भवति? ध्वनिना स्फोटः अभिव्यक्तः भवति। तर्हि तत्र अभिव्यञ्जकभावः एव योग्यः, न तु जन्यजनकभावः इति एतस्याः कारिकायाः आशयः। अर्थात् एतयोः सम्बन्धः, ध्वनिस्फोटयोः सम्बन्धः व्यङ्ग्यव्यञ्जकसम्बन्धः, न तु जन्यजनकभावः इति। तत्र विरुद्धपरिमाणेषु वज्र आदर्शजलादिषु पर्वतादिस्वरूपाणां भावानां, भावानां नाम पदार्थानां, भावानाम् इत्युक्ते पदार्थानाम् इत्युक्तर्थः, पर्वतादीनां भावानाम् इति पदार्थानां, पर्वतादीनां, चन्द्रादीनां च सम्भवः, सम्भवः नाम उपपत्तिसम्भवः, उत्पत्तिसम्भवः इत्यर्थः। उत्पत्ति इति तत्र योजयेत्, उत्पत्तिसम्भवः, उत्पन्नः अभवत् इति न भवति, उत्पत्तिसम्भवः नास्ति। यद् महापरिमाणानां पर्वतहस्त्यादीनां लघुपरिमाणेषु तत्र एतत् अहं पठन् अस्मि। अयं यद् तत्र पश्यतु, अयं भावः यद् महापरिमाणानां पर्वतहस्त्यादीनां लघुपरिमाणेषु दर्पणादिषु समावेशः, समावेश अभावेन तदारम्भकाणां तदवयवानां भानाभावेन तत्र न उत्पत्तिसम्भवः इति उक्तम्। तदारम्भकाणां तदवयवानां भानाभावेन तत्र न उत्पत्तिसम्भवः, किन्तु दर्पणादिसम्बन्धे तेषामेव पर्वतादीनां तथा अवभासः जायते इति न दृष्टान्त असङ्गतिः। अत्र दृष्टान्तस्य असङ्गतिः नास्ति। अस्माकं विषयः आसीत् अयं दृष्टान्तः असङ्गतः, दृष्टान्तस्य असङ्गतिः अस्ति इति पूर्व अस्माभिः किमासीत् अवतारिकायाम् उक्तमासीत्। तर्हि अत्र तथा नास्ति, अत्र तथा नास्ति, अत्र तेन कोऽपि दोषः नास्ति, दृष्टान्तस्य असङ्गतिः नास्ति इत्यर्थः। तावदेव एतस्मिन् विषये वक्तव्यमस्ति। अग्रे गच्छामः इति मन्ये। विरुद्धपरिमाणेषु वज्रादर्शजलादिषु पर्वतादिस्वरूपाणां भावानां नास्ति सम्भवः। एतस्मिन् प्रकरणे अन्तिमा कारिका 1+100 इति कारिका।
उपसंहारः भवति। अस्य विषयस्य उपसंहारः अस्ति। एवं व्यञ्जकध्वनि कालकृतं, व्यञ्जकध्वनि तस्य कालेन कृतं, कालकृतं व्यञ्जकध्वनि कालकृतं स्फोटे कालभेदम् उपपाद्य उपसंहरति। अर्थात् पदवाक्यानां यः कालभेदः भवति, कालभेदः वा भवतु वृत्तिभेदः वा भवति, तद् केवलं व्यञ्जकध्वनिकृतम् एव अस्ति, न तु शब्दस्य न तु स्फोटस्य इति उपपाद्य एतस्य विषयस्य उपसंहारं करोति आचार्यः। तदेव एवं व्यञ्जकध्वनिकालकृतं स्फोटे कालभेदम् उपपाद्य उपसंहरति इति उक्तम्। दीर्घावतारिका नास्ति, सामान्य अवतारिका अस्ति। तेन इदानीं वयं साक्षात् कारिकां प्रति गच्छामः। पठामि। तस्मादभिन्नकालेषु तस्मादभिन्नकालेषु वर्णवाक्यपदादिषु वर्णवाक्यपदादिषु वृत्तिकालस्वकालश्च वृत्तिकालः स्वकालश्च नादभेदाद्विभाव्यते। नादभेदाद्विभाव्यते। पुनरेकवारं। तस्मादभिन्नकालेषु तस्मादभिन्नकालेषु वर्णवाक्यपदादिषु वर्णवाक्यपदादिषु वृत्तिकालस्वकालश्च वृत्तिकालः स्वकालश्च नादभेदाद्विभाव्यते। नादभेदाद्विभाव्यते। तत्र पदच्छेदः तस्मात् अभिन्नकालेषु वर्णवाक्यपदादिषु वृत्तिकालः स्वकालः च नादभेदात् विभाव्यते इति अस्ति। तस्मात् अभिन्नकालेषु वर्णवाक्यपदादिषु वृत्तिकालः स्वकालश्च नादभेदात् विभाव्यते इति पदच्छेदः। तस्मात् इति अर्थः। तस्मात् तस्मात् इत्युक्ते व्यङ्ग्ये व्यञ्जकधर्म अनुगम दर्शनात् इति तस्मात्। तस्मात् इत्युक्ते व्यङ्ग्ये व्यञ्जकधर्म अनुगम दर्शनात् इत्युक्ते व्यङ्ग्ये शब्दे व्यञ्जकस्य ध्वनेः धर्मानुगमः दृश्यते। तेन कारणेन पूर्वमुक्तः विषयः। व्यङ्ग्ये व्यञ्जकधर्मस्य अनुगमः अस्ति इति वयम् आतितः अस्माकं सिद्धान्तः सः। व्यङ्ग्ये व्यञ्जकस्य धर्मः भवति। यदा वयं जपाकुसुम स्फटिक इत्यादि उदाहरणानि वयम् उक्तवन्तः। तर्हि व्यङ्ग्ये व्यञ्जकधर्मानुगमदर्शनात् अभिन्नकालेषु वर्णवाक्यपदादिषु स्फोटेषु स्वकालः वृत्तिकालः च नादभेदात् विभाव्यते। अर्थात् स्फोटेषु विभाव्यते। स्फोटेषु विभाव्यते। स्फोटेषु किं स्फोटेषु विभाव्यते। विभाव्यते इति वर्तते इव भासते। विभाव्यते इत्यस्य प्रतीयते इति अर्थः। तस्मात् प्रतीयते। किं कुत्र प्रतीयते इति द्रष्टव्यम् अस्माभिः। तस्मात् प्रतीयते। तस्मात् इत्यस्य उत्तरं, तस्मात् इत्यस्य विवरणम् अस्माभिः कृतं पूर्वं
व्यङ्ग्ये व्यञ्जकधर्मानुगमदर्शनात् स्फोटेषु प्रतीयते। स्फोटेषु प्रतीयते। कुत्र प्रतीयते इति विषयः। प्रतीयते अथवा विभाव्यते। कुत्र किं विभाव्यते? कुत्र इत्यस्य उत्तरमस्ति स्फोटेषु। स्फोटेषु इति बहुवचनं किमर्थं? तत्र उक्तं वर्ण वाक्य पदादिषु स्फोटेषु। वर्णस्फोटे वा भवतु, पदस्फोटे अथवा वाक्यस्फोटे इत्यर्थः। तदेव तत्र स्फोटेषु इति अस्माभिः तत्र अनुवर्तनीयम्। अर्थात् तत्र वर्ण वाक्य पदादिषु स्फोटेषु इति। वर्ण वाक्य पदादिषु स्फोटेषु इत्युक्ते वर्णस्फोटे पदस्फोटे वाक्यस्फोटे च इत्यर्थः। वर्ण वाक्य पदादिषु विभाव्यते। किं विभाव्यते? स्वकालः वृत्तिकालः च विभाव्यते। स्वकालः अपि प्रतीयते, स्फोटेषु स्वकालः अपि प्रतीयते, वृत्तिकालः अपि प्रतीयते। वस्तुतः नास्ति। किमर्थं? तदेव उक्तं, वस्तुतः कालभेदः अत्र नास्ति। तस्य स्फोटेषु इत्यस्य अपरविशेषणमस्ति अभिन्नकालेषु, स्वतः कालभेदरहितेषु इत्यर्थः। व्यङ्ग्ये व्यञ्जकधर्मानुगमदर्शनात् स्वतः कालभेदरहितेषु वर्णवाक्यपदादिषु स्फोटेषु प्रतीयते। तद् वस्तुतः तत्र किमपि नास्ति, भेदः नास्ति, परन्तु तत्र भेदः प्रतीयते। कीदृशः? किं प्रतीयते? स्वकालः वृत्तिकालश्च प्रतीयते। स्वकालः नाम ह्रस्व दीर्घ प्लुतादि कालाः। वृत्तिकालः नाम वेगेन वदति, मन्दं वदति, मध्यमं वदति इति द्रुत मध्यम विलम्बित इत्यादि कालाः ते वृत्तिकालाः इति उच्यन्ते। तर्हि स्वकालः वृत्तिकालश्च विभाव्यते, प्रतीयते। वस्तुतः कालः नास्ति, कालभेदः नास्ति। स्फोटस्य न ह्रस्वः न दीर्घः न प्लुतः न द्रुत न विलम्बित न मध्यम। एतत् सर्वस्मात् अभिन्नमस्ति, अभिन्नमस्ति। तस्मात् केन कारणेन तत्र व्यङ्ग्ये व्यञ्जकधर्मः अस्ति इति कृत्वा व्यङ्ग्ये व्यञ्जकधर्मानुगमदर्शनात् अभिन्नकालेषु इत्युक्ते स्वतः कालभेदरहितेषु वर्णवाक्यपदादिषु तदाख्यस्फोटेषु स्वकालः वृत्तिकालः च प्रतीयते। केन कारणेन प्रतीयते? केन कारणेन प्रतीयते? नादभेदात् इति। तस्य उत्तरं नादभेदात् प्रतीयते। नादभेदात् स्वकालः वृत्तिकालः च प्रतीयते। अर्थात् वृत्तिकालः इत्युक्ते धृतादिवृत्तिकालः, स्वकालः इत्युक्ते स्वीयस्य स्वाभिव्यञ्जकस्य प्राकृतध्वनेः मात्रादिकालश्च। मात्रादिकालश्च इति ह्रस्वदीर्घप्लुतः। वस्तुतः ह्रस्वदीर्घप्लुतादिभेदः प्राकृतध्वनौ आधारितम् अस्ति। द्रुत मध्यम विलम्बित शब्दवृत्तयः वैकृतध्वनौ आधारितः भवति इति भेदः अस्ति। अर्थात् तत्र प्राकृतध्वनेः भेदः अस्ति ह्रस्वदीर्घप्लुतादयः, वैकृतध्वनेः भेदः अस्ति द्रुत मध्यम विलम्बित इत्यादि वृत्तिकालः। एतस्मिन् मध्ये भेदः अस्ति। ह्रस्वदीर्घप्लुतकालः इति प्राकृतध्वनेः भेदः। तदेव नादभेदात्, नादभेदात् इति सः भेदः ह्रस्वदीर्घप्लुत इति भेदः कुत्र वर्तते? प्राकृतध्वनौ वर्तते।
द्वितीयः भेदः वृत्तिकालभेदः इत्युक्ते द्रुत मध्यम विलम्बित सः भेदः सः कालभेदः कुत्र वर्तते सः कालभेदः वर्तते वैकृतध्वनौ तर्हि नादः इति ध्वनि नादभेदः इत्युक्ते ध्वनिभेदः नादभेदात् नादभेदात् इत्युक्ते ध्वनिभेदात् इत्यर्थः ध्वनिः द्विधा ध्वनिः द्विधा प्राकृतध्वनिः वैकृतध्वनिः तदेव स्वकालः इत्युक्ते स्वीयस्य स्व अभिव्यञ्जकस्य कालः स्वकालस्य विवरणमस्ति स्वकालो नाम स्वीयस्य स्व अभिव्यञ्जकस्य कः अस्ति अभिव्यञ्जकः प्राकृतध्वनिः स्फोटस्य अभिव्यञ्जकः प्राकृतध्वनिः तर्हि स्वीयस्य स्व अभिव्यञ्जकस्य प्राकृतध्वनेः मात्रादिकालः विभाव्यते कुत्र विभाव्यते स्फोटे विभाव्यते प्रतीयते तर्हि नादभेदः इति द्वयमपि उक्तं प्राकृत वैकृत ध्वनिभेदात् नादभेदात् इत्युक्ते प्राकृत वैकृत ध्वनिभेदात् वृत्तिकालः द्रुतादिवृत्तिकालः स्वकालः ह्रस्वदीर्घप्लुतादिकालः च प्रतीयते न तु तत्र वास्तवः तादृशकालसम्बन्धः अस्ति इति भावः तत्र सारांशः एषः वस्तुतः तत्र न तु तत्र वास्तवः तादृशकालसम्बन्धः स्फोटे कोऽपि कालसम्बन्धः नास्ति न तु ह्रस्वदीर्घप्लुतादि स्वकालः वा न तु द्रुत मध्यम विलम्बितादि वैकृतध्वनिकालः एतयोः उभयोरपि तत्र कोऽपि सम्बन्धः नास्ति तत्र तदेव किञ्चित् यदा तत्र अधिकविवरणस्य आवश्यकता नास्ति सारांशः एवमस्ति स्फोटे ह्रस्वादिभेदः वा द्रुतमध्यमादिभेदः वा नास्ति ह्रस्वादिभेदः प्राकृतध्वनेः भेदः अस्ति द्रुतादयः वैकृतध्वनेः स्वभावः अस्ति प्राकृतध्वनेः उपरागेण विना स्फोटस्य भासः न भवति तद्वयं जानीमः यदा वयं जानीमः स्फोटस्य ध्वनेः यः स्वभावः भवति सः स्वभावः तु स्फोटे दृश्यते एव यदा वयं जवाकुसुमं पार्श्वे अस्ति चेत् स्फटिके तस्य रागः दृश्यते एव इव इत्युक्ते ध्वनेः कालः स्फोटस्य कालः इव प्रतीयते ध्वनेः कालः ह्रस्वदीर्घप्लुतादिकालः स्फोटस्य कालः इव प्रतीयते तत् प्राकृतध्वनेः उपरागः अस्ति स उपाधि अस्ति सः उपाधि अस्ति कारणम् उपाधिना विना तद्विना कालभेदरहितस्य स्फोटस्य अनिवार्यमस्ति सा उपाधि तद्विना अभिव्यक्तिः न भवति स्फोटस्य तस्मात् तद् अनिवार्यमस्ति उपाधि अनिवार्यमस्ति उपाधि नाम ध्वनिः परन्तु द्रुता मध्यमा इत्यादि तत् स्फोटात् भिन्नमपि कर्तुं शक्यते कारणं प्राकृतध्वनेः इव वैकृतध्वनि स्फोटस्य अभिव्यञ्जकः नास्ति प्राकृतध्वनिः अभिव्यञ्जकः अस्ति वैकृतध्वनिः तु किं नास्ति स्फोटस्य अभिव्यञ्जकः नास्ति अर्थात् प्राकृतध्वनिना यः विषयः अभिव्यक्तः जातः तस्य कालः इतोपि अग्रे दीर्घीकरोति इति तस्य तावदेव कार्यमस्ति वैकृतध्वनेः नादः इतोपि अग्रे अग्रे गच्छति तावदेव अन्यत् किमपि नास्ति इत्युक्ते स्फोटस्य उपलब्धौ अनिवार्य अस्ति प्राकृतध्वनि
अनन्तरं स्फोटकालस्य दीर्घनिमित्तं यदस्ति वैकृतध्वनि, एतद्द्वयम् अपि स्फोटस्य स्वभावः नास्ति। तत्सर्वं ह्रस्वदीर्घादिभावः वा कालः वा भवतु, द्रुतमध्यमविलम्बित इति वृत्तिकालः वा भवतु, एतत् सर्वं वस्तुतः ध्वनेः स्वभावः भवति इति। एतत् सर्वं स्फोटस्य स्वभावः नास्ति इत्युक्त्वा आचार्यः अत्र एतं विषयम् अत्र उपसंहरति इति 1,100तमा कारिका। तस्मात् अभिन्नकालेषु वर्णवाक्यपदादिषु स्फोटेषु नादभेदात् स्वकालः वृत्तिकालः च विभाव्यते इति अन्वयः। पूर्णमन्वयम्। तस्मात् इत्यस्य व्यङ्ग्ये व्यञ्जकधर्मानुगमदर्शनात् इति। तस्मात् अभिन्नकालेषु स्वतः कालभेदरहितेषु वर्णवाक्यपदादिषु इत्युक्ते वर्णस्फोटे पदस्फोटे वाक्यस्फोटे च नादभेदात् प्राकृत वैकृत ध्वनीनां भेदात् प्राकृत वैकृत ध्वनि भेदात् स्वकालः द्रुतात् स्वकालः नाम स्वीय स्व अभिव्यञ्जकस्य प्राकृत ध्वनेः मात्रादिकालः ह्रस्वदीर्घ प्लुतादिकालः वृत्तिकालश्च इत्युक्ते वैकृत ध्वनेः द्रुत मध्यम विलम्बित इति कालः च विभाव्यते प्रतीयते इत्यर्थः। पठित्वा अग्रे गच्छामः। तस्मादभिन्नकालेषु वर्णवाक्यपदादिषु वर्णवाक्यपदादिषु वृत्तिकालस्वकालश्च वृत्तिकालस्वकालश्च नादभेदाद्विभाव्यते नादभेदाद्विभाव्यते। इदानीम् अस्माकम् अग्रिमः विषयः संख्या कारिकायाः 2,100तः आरभ्य 6,100 पर्यन्तं विषयः। पञ्चकारिकाः सन्ति। ध्वनिस्फोटयोः स्वरूपकथनमस्ति अग्रिमः विषयः। ध्वनिस्फोटयोः किं स्वरूपकथनं भवति इति अत्र अग्रिमः विषयः भवति। तत्र अन्तर्गतविषयाः द्वित्रिविषयाः भवन्ति तत्र चर्चायां। ध्वनि अनन्तरं स्फोटः अनन्तरं ध्वनि, एतयोः स्वरूपपरिचयः। स्फोट तथा ध्वनि तस्य स्वरूपं, स्फोटस्य कालस्य एकत्वं, तस्मिन् विषये मतभेदाः सन्ति। तत्सर्वम् अत्र इदानीं चर्च्यते पञ्चकारिकासु। ध्वनि स्फोट विषयः पञ्चकारिकाः। नादस्फोटयोः स्वरूपमाह इति तत्र अवतारिका। इदानीं कार्यपक्षे नादस्फोटयोः स्वरूपमाह। कार्यपक्षो नाम अनित्यं, शब्दः अनित्यं
इति ये वदन्ति तेषां पक्षः। शब्दस्य अनित्यत्ववादिनः अर्थात् शब्दः उत्पन्नः भवति इति केषाञ्चन मतम्। शब्दः उत्पन्नः भवति इति, उत्पन्नः भवति इत्युक्ते शब्दः कार्यं, कार्यः इति, शब्दः कार्यः इति, कार्यपक्षः इति च। वैयाकरणाः शब्दनित्यवादिनः, शब्दः शब्दकार्यवादिनः न। इदं मतं शब्दकार्यवादिनां, तदेव इदानीं कार्यपक्षे नादस्फोटयोः स्वरूपम् आह। तत्र तेषां मतं किमस्ति इति वयं पश्यामः। तत्र एवमस्ति, तेषां मतम् एवमस्ति, कण्ठ ताल्वादिस्थानेषु वायोः संयोगविभागेन यः ध्वनिः उत्पन्नः भवति तस्मात् स्फोटः उत्पन्नः भवति इति तेषां मतम्। तेषां तथा मतमस्ति। इत्युक्ते कण्ठताल्वादि स्थानेषु वायु अभिघातेन अथवा वायोः संयोग विभागाभ्याम् उत्पन्नेन ध्वनिना शब्दः उत्पन्नः भवति इति। ध्वनिः प्रथमम् उत्पन्नः भवति, तस्मात् शब्दः उत्पन्नः भवति। तत् प्रथमं स्फोटः। तदनन्तरं तेषां मतानुसारं तस्सः स्फोटः। तदनन्तरं तेन सह ये शब्दाः भवन्ति ते ध्वनयः इति तेषां मतम्। अर्थात् वैयाकरणानां प्राकृतध्वनि तेषां कृते शब्दः स्फोटः, वैयाकरणानां वैकृतध्वनि तेषां कृते ध्वनि इति अस्ति। इति भेदः भवति अन्येषां कार्यपक्षवादिनां चिन्तनभेदः एषः। वैयाकरणानां प्राकृतध्वनि तेषां कृते शब्दः, तेन कारणेन ते शब्दः नित्यः नास्ति इति वदति। कारणं तस् अस्माकं दृष्ट्यापि प्राकृतध्वनि नित्यं नास्ति, परन्तु प्राकृतध्वनेः ते शब्द इति व्यवहरन्ते। प्राकृतध्वनिं शब्द इति व्यवह्रियन्ते कार्यपक्षवादिनः। अनन्तरं वैयाकरणानां वैकृतध्वनिः अस्ति खलु, सः ध्वनिः तु तेषां दृष्ट्या किं भवति, तेषां दृष्ट्या ध्वनिः भवति इति भेदः भवति। तस्मात् तेषां पक्षे कथं तेषां प्रतिपादनम् इति वयम् अत्र पश्यामः। इदानीं कारिकां पठामः, तदनन्तरं तस्य विवरणं कुर्मः। यत् संयोगविभागाभ्यां करणैरुपजन्यते तस्फोटः शब्दजा शब्दा ध्वनयो अन्यैरुदाहृताः यत्संयोगविभागाभ्यां करणैरुपजन्यते तस्फोटः शब्दजा शब्दा ध्वनयो अन्यैरुदाहृताः। तत्र पश्यामः, यः
संयोग विभागाभ्यां करणैः उपजन्यते सः स्फोटः शब्दजाः शब्दाः ध्वनयोः अन्यैः उदाहृताः। यः संयोग विभागाभ्यां करणैः उपजन्यते सः स्फोटः शब्दजाः शब्दाः ध्वनयः अन्यैः उदाहृताः इति कारिकायाः पदच्छेदः। अन्यैः पश्यामः। अन्यैः करणैः इति। अन्यैः करणैः अन्यैः इत्युक्ते पक्षभेदं दर्शयति। अन्यैः इत्युक्ते अन्यैः स्फोटकार्यत्ववादिभिः इत्यर्थः। अन्यैः इत्युक्ते ये जनाः ये आचार्याः स्फोटः कार्यम् इति वदन्ति ते तान् उद्दिश्य अन्यैः इति उक्तमत्र। अन्यैः इत्युक्ते स्फोट कार्यत्ववादिनः वादिभिः इत्यर्थः। आचार्यैः इत्यर्थः। तो अन्यैः इत्यस्य विवरणं कृतं मया। स्फोट कार्यत्ववादिभिः आचार्यैः इत्यर्थः। तेषां मते करणैः करणैः इत्युक्ते कण्ठताल्वादिभिः इत्यर्थः। करणैः नाम ध्वनि उत्पन्नस्य ध्वनि उत्पत्तेः करणानि। ध्वनि उत्पत्तेः करणानि नाम किं? कण्ठताल्वादि स्थानानि। कण्ठताल्वादिभिः संयोग विभागाभ्यां कस्य संयोग विभागाभ्यां वायोः इति योजनीयम् अस्माभिः। वायोः इति योजनीयम्। वायोः इति नास्ति तत्र, वायोः इति अस्माभिः योजनीयम्। करणैः वायोः संयोग विभागाभ्यां वायु आयाति तदु वस्तुतः तस्य संयोग विभागाभ्यां है न। तत्र वायुः आयाति संयोगः भवति वियोगः भवति। तेन कारणेन यदा ककार उच्चारणं वयं पश्यामः, यदा प्रथमं संयोगः भवति तदनन्तरं वियोगः भवति तर्हि क इति उत्पद्यते, च इति उत्पद्यते। प्रथमं संयोगः भवति तदनन्तरं वियोगः भवति तर्हि च इति उच्यते। तर्हि सर्वेषामपि वर्णानाम् उच्चारणे वायोः संयोग विभागः अस्ति। तर्हि संयोग विभागाभ्यां किं भवति? यः उपजन्यते। यः उपजन्यते इत्युक्ते तेषां दृष्ट्या यः शब्दः उपजन्यते सः स्फोटः अस्ति। तत्र यः शब्दः उपजन्यते सः स्फोटः अस्ति। शब्द स्फोट कार्यवादिनां पक्षे इत्युक्ते तं वयं किं वदामः? वैयाकरणाः प्राकृतध्वनि इति। संयोग विभागाभ्यां यः शब्दः उपजन्यते तद् वैयाकरणानां शब्द नित्यत्ववादिनां पक्षे सः तु किमस्ति? प्राकृतध्वनिः अस्ति। परन्तु शब्द कार्यवादिनां पक्षे सः तु शब्दः अस्ति, सः स्फोटः अस्ति। अर्थात् वैयाकरणानां प्राकृतध्वनिः स्फोटकार्यत्ववादिनां स्फोटः अस्ति इति भेदः। तदेव उक्तं तत्र अन्यैः करणैः वायोः संयोग विभागाभ्यां यः शब्दः उपजन्यते। शब्दः इति अस्माभिः स्वीकरणीयं। शब्दः इति नास्ति, शब्दः इति योजनीयं। यः शब्दः उपजन्यते सः स्फोटः अस्ति। अन्यैः स्फोटकार्यत्ववादिभिः आचार्यैः एवं कथितं। सः स्फोटः अस्ति। शब्दजाः शब्दाः ध्वनयः
अर्थात शब्दात् पुनः अग्रे ये शब्दाः भवन्ति अग्रे अग्रे यदा तद् वीचीतरङ्गन्यायेन एकस्य उच्चारणानन्तरम् उच्चारणकाले उत्पन्नः भवति तदनन्तरम् अपरस्य श्रवणेन्द्रियप्राप्तिपर्यन्तं वीचीतरङ्गन्यायेन शब्दः गच्छति। तर्हि सः कालः तदेव शब्दजा शब्द इत्युच्यते। अर्थात् शब्दः पार्श्वे यः स्थितः तस्य श्रवणेन्द्रियपर्यन्तं गच्छति। तस्मिन् समयेपि शब्दः अस्ति एव। यदा वयम् उच्चारणं कुर्मः तदनन्तरम् अपरस्य श्रवणेन्द्रियपर्यन्तं वीचीतरङ्गन्यायेन शब्दस्य गमनं भवति। सः कालः ध्वनि तदेव शब्दजा शब्द इत्युच्यते। तस्य कालस्य एतेषां विवरणमस्ति शब्दजाः शब्द। अर्थात् स्फोटाख्यः पूर्वशब्दः। पूर्वशब्दस्य किं नाम उक्तं? शब्द इति उक्तवन्तः। स्फोटः। तस्मात् जाताः अन्ये शब्दाः ते ध्वनयः इति उच्यन्ते। वैयाकरणानां सः ध्वनिः वैकृतध्वनिः अस्ति। अर्थात् वीचीतरङ्गन्यायेन द्रुतमध्यमा विलम्बिता इति वृत्तिभेदेन सह श्रोतुः श्रवणपुटपर्यन्तं श्रवणेन्द्रियपर्यन्तं यः ध्वनिः गच्छति सः ध्वनिः शब्दजा शब्द इति एते तस्य ध्वनि इति वदन्ति। वैयाकरणानां सः वैकृतध्वनि अस्ति। तर्हि इदानीं सरलतया वदामः चेत् वैयाकरणानां प्राकृतध्वनि एतेषां कृते स्फोटः, वैयाकरणानां वैकृतध्वनि एतेषां कृते ध्वनिः इति शब्द कार्यत्ववादिनां मते भेदः अस्ति। इति शब्द कार्यत्ववादिनां मते भेदः अस्ति। एषः भेदः अस्ति। तर्हि तत्र तदेव विवरणमस्ति। शब्दः कार्यम् अथवा उत्पन्नं भवति इति तेषां मतम्। तत्र तेषां कृते व्यक्तिस्फोटः वा जातिस्फोटः वा किमपि नास्ति। तेषां चिन्तनानुसारं करणैः वायुसंयोगविभागेन यः उत्पन्नः भवति शब्दः सः स्फोटः। शब्दनित्यत्ववादिनां एषः ध्वनिः प्राकृतध्वनिः तेषां कृते शब्दः। वीचीतरङ्गन्यायानुसारं शब्देभ्यः पुनः शब्दाः भवन्ति तद् श्रोतुः श्रवणेन्द्रियपर्यन्तं गच्छति इति वैशेषिकमतम्। एतस्य शब्दस्य एतस्मात् शब्दात् यः शब्दः उत्पन्नः भवति तस्मात् एतस्मात् शब्दात् यः शब्दः भवति ते किं वदन्ति? प्राकृतध्वनेः शब्दः इति वैकृतध्वनेः ध्वनि इति स्वीकृतम्। तेन कारणेन तेषां दृष्ट्या शब्दः अनित्यः। कारणं प्राकृतध्वनिः अस्ति। प्राकृतध्वनिः वैयाकरणानां कृतेपि अनित्यमस्ति। परन्तु वैयाकरणानां प्राकृतध्वनिम् अन्ये मतावलम्बिनः कार्यपक्षवादिनः तस्य शब्द इत्युच्यते। तेन कारणेन सः शब्दः अनित्यः भवति। तेन वीचीतरङ्गन्यायेन यः श्रोतुः इन्द्रियपर्यन्तं गच्छति सः वैशेषिकानां मते किं भवति? ध्वनिः भवति। प्रथम उच्चारित शब्दः भवति, ध्वनिः भवति, तद् तेषां कृते स्फोटः भवति इति भेदः। तत्र एकः क्रमः न्यूनः जातः। अस्माकं शब्दः अनित्यः, तस्य अनित्यस्य व्यङ्ग्यस्य शब्दस्य व्यञ्जकरूपेण प्राकृतध्वनिः भवति। तदनन्तरं श्रोतु इन्द्रियपर्यन्तं नयति वैकृतध्वनिः। वैशेषिकानां वा शब्दकार्यत्वपक्षे भिन्नं मतं। तेषां मतं वायु अभिसंयोगेन यः शब्दः उत्पन्नः भवति सः एव स्फोटः। श्रोत्रेन्द्रियपर्यन्तं यद् गच्छति सः ध्वनिः इति भेदः।
इति तत्र कार्यपक्षे नाथस्फोटयोः तेषां स्वरूपम् एवमस्ति। तेषां स्वरूपं स्फोटकार्यत्ववादिनां मतमेतत्। तावदेव एतस्य विवरणम् अस्ति। तर्हि पुनरपि एकवारम् अन्वयं पश्यामः। अन्यैः करणैः वायोः संयोगविभागाभ्यां यः शब्दः उपजन्यते सः स्फोटः अस्ति। शब्दजाः शब्दाः ध्वनयः इति उदाहृताः इति अस्माभिः तत्र योजनीयम्। इति उदाहृताः इति तस्य आशयः। इति तावत्पर्यन्तमेव तत्र वक्तव्यमस्ति। पठामः। यस्संयोगविभागाभ्यां संयोगविभागाभ्यां करणैरुपजन्यते करणैरुपजन्यते सस्फोटशब्दजा शब्दा सस्फोटशब्दजा शब्दा ध्वनयो अन्यैरुदाहृताः ध्वनयोरन्यैरुदाहृताः। अस्तु, इदानीं वयम् अत्र तिष्ठामः।